महाशास्त्र महादेवो महादेवसुतो व्ययः लोककर्ता लोकभर्ता लोकहर्ता परात्परः त्रिलोकरक्षको दन्वी तपस्वी भूतसैनिकः मंत्रवेदी महावेदी मारुतो जगदीश्वरः लोकाध्यक्षो ग्रणे श्रीमानप्रमेय पराक्रमः सिंहारूढो गजारूढो हयारूढो महेश्वरः नानाशास्त्रधरो नर्घो नानाविद्याविशारदः नानारूपधरो वीरो नानाप्राणिनिषेवितः भूतेशो भूतिदो भृत्यो भुजङ्गाभरणोत्तमः इक्षुधन्वी पुष्पबाणो महारूपो महाप्रभुः मायादेवी सुतो मान्यो महानीतो महागुणः महाशैवो महारुद्रो वैष्णवो विष्णुपूजकः विघ्नेशो वीरभद्रेशो भैरवो षण्मुखध्रुवः मेरुशृङ्गसमासीनो मुनिसङ्गनिषेवितः देवो भद्रो जगन्नाथो गणानाथो गणेश्वरः महायोगी महामाया महाज्ञानी महास्थिरः देवशास्ता भूतशास्ता भीमः सपराक्रमः नागहारो नागकेशो व्योमकेश सनातनः सगुणो निर्गुणो नित्यो नित्यतृप्तो निराश्रयः लोकाश्रयो गणाधीशश्चतुष्षष्टिकलामयः रुद्रजुंसामरूपी च मल्लकासुरभञ्जनः विमोतिर्दैत्यमथनो प्रकृतिः पुरुषोत्तमः कालज्ञानी महाज्ञानी कामदः कमलेक्षणः कल्पवृक्षो महावृक्षो विद्यावृक्षो विभूतिदः संसारतापविच्छेत्ता पशुलोकभयङ्करः रोगहन्ता प्राणदाता परगर्वविभञ्जनः सर्वशास्त्रार्थतत्त्वज्ञो नीतिमान् पापभञ्जनः पुष्कलापूर्णसंयुक्तो परमात्मा सतां गतिः अनन्तादित्यसङ्काशः सुब्रह्मण्यानुजो बली भक्तानुकम्पी देवेशो भगवान् भक्तवत्सलः इति श्री अय्यप्पाष्टोत्तरनामस्तोत्रम्।